पिङ्गलायै नमः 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 पिङ्गलायै नमः
नमः पिङ्गलायै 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 नमः
पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै नमः पिङ्गलायै